विश्वामित्र तपः फलां प्रियतरां विप्रालिसं सेवितां नित्यानित्य विवेकदां स्मितमुखीं खंडेन्दुभूषोज्ज्वलां ताम्बूलारुणभासमानवदनां मार्ताण्डमध्यस्थितां गायत्रीं हरिवल्लभां त्रिनयनां ध्यायामि पञ्चाननां जातिपङ्कजकेतकीकुवलयैः सम्पूजिताङ्घ्रिद्वयां तत्त्वार्थात्मिकवर्णपङ्क्तिसहितां तत्त्वार्थबुद्धिप्रदां प्राणायामपरायणैर्बुधजनैः संसेव्यमानां शिवां गायत्रीं हरिवल्लभां त्रिनयनां ध्यायामि पञ्चाननां मञ्जीरध्वनिभिः समस्तजगतां मञ्जुत्वसंवर्धिनीं विप्रप्रेङ्खितवारिवारितमहा रक्षोगणां मृण्मयीं जप्तुः पापहरां जपासुमनिभां हंसेन संशोभितां गायत्रीं हरिवल्लभां त्रिनयनां ध्यायामि पञ्चाननां काञ्चीचेलविभूषितां शिवमयीं मालार्धमालादिकां निभ्राणां परमेश्वरीं शरणदां मोहान्धबुद्धिच्छिदां भूरादित्रिपुरां त्रिलोकजननीमध्यात्मशाखानुतां गायत्रीं हरिवल्लभां त्रिनयनां ध्यायामि पञ्चाननां ध्यातुर्गर्भकृशानुतापहरणां सामात्विकां सामगां सायंकालसुसेवितां स्वरमयीं दूर्वादलश्यामलां मातुर्दास्यविलोचनैकमतिमत्खेटीन्द्रसंराजितां गायत्रीं हरिवल्लभां त्रिनयनां ध्यायामि पञ्चाननां सन्ध्यारागविचित्रवस्त्रविलसद्विप्रोत्तमैः सेवितां ताराहारसुमालिकां सुविलसद्रत्रेन्दुकुम्भान्तरां राकाचन्द्रमुखीं रमापतिनुतां शङ्खादिभास्वत्करां गायत्रीं हरिवल्लभां त्रिनयनां ध्यायामि पञ्चाननां वेणीभूषितमालकध्वनिकरैर्भृङ्गैः सदा शोभितां तत्त्वज्ञानरसायनज्ञरसना सौदभ्रमन्भ्रामरीं नासालङ्कृतमौक्तिकेन्दुकिरणैः सायन्तमच्छेदिनीं गायत्रीं हरिवल्लभां त्रिनयनां ध्यायामि पञ्चाननां पादाब्जान्तररेणुकुङ्कुमलसत्फालद्युरामावृतां रम्भानाट्यविलोकनैकरसिकां वेदान्तबुद्धिप्रदां वीणा वेणुमृदङ्गकाहलरवान् देवैकृतान् शृण्वतीं गायत्रीं हरिवल्लभां त्रिनयनां ध्यायामि पञ्चाननां हत्यापानसुवर्णतस्करमहा गुर्वङ्गनासाङ्गमान् दोषाञ्छैलसमान् पुरन्दरसमा संच्छिद्य सूर्योपमा गायत्रीं श्रुतिमातुरेकमनसा सन्ध्यासु ये भूसुरा जप्त्वा यान्ति परां गतिं मनुमिमं देव्याः परं
वेदिका।